कठोपनिषत्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। शान्ति शान्ति शान्तिः। अन्यश्रेयो अन्यदुतैव प्रेयस्ते उभे नानार्थे पुरुषपुंसि नीतः तयो श्रेय आददानस्य साधु भवति हीयते अर्थाद्य उप्रेयो वृणीते। श्रेयश्च प्रेयश्च मनुष्यमेतस्थौ सम्परीत्य विविनक्ति धीरः श्रेयो हि धीरो अभिप्रेयसो वृणीते प्रेयो मन्दो योगक्षेमाद् वृणीते। सर्वे वेदा यत्पदमामनन्ति तपागुंसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदगुं सङ्ग्रहेण ब्रवीम्योमित्येतत्। एतद्येवाक्षरं ब्रह्म एतद्येवाक्षरं परम् एतद्येवाक्षरं ज्ञात्वा यो यदिच्छति तस्य तत्। एतदालम्बनं श्रेष्ठम् एतदालम्बनं परम् एतदालम्बनं ज्ञात्वा ब्रह्मलोके महीयते। न जायते म्रियते वा विपश्चिन्नायं कुतश्चिन्न बभूव कश्चित् अजो नित्य शाश्वतो अयं पुराणो न हन्यते हन्यमाने शरीरे। अनोरणीयान् महतो महीयान् आत्मास्य जन्तो निहितो गुहायां तमक्रतु पश्यति वीतशोको धातु प्रसादान् महिमानमात्मनः। आसीनो दूरं व्रजति शयानो याति सर्वतः हस्तं मदामदं देवं मदन्यो ज्ञातुमर्हति। अशरीरगुं शरीरेष्वनवस्थेष्वस्थितम् महान्तं विभुमात्मानं मत्वा धीरो न शोचति। नायमात्मा प्रवचनेन लभ्यो न मेधया न बहुना श्रुतेन यमेवैष वृणुते तेन लभ्यस्तस्यैष आत्मा विवृणुते तनूगुस्वाम्। आत्मानगुं रतिनं विद्धि शरीरगुं रतमेव तु बुद्धिं तु सारथिं विद्धि मनः प्रग्रहमेव च। इन्द्रियाणि हयानाहुर्विषयागुस्तेषु गोचरान् आत्मेन्द्रियामनुयुक्तं भोक्तेत्याहुर्मनीषिणः। यस्त्वविज्ञानवान् भवत्ययुक्तेन मनसा सदा तस्येन्द्रियाण्यवश्यानि दुष्टाश्वा इव सारथेः। यस्तु विज्ञानवान् भवति युक्तेन मनसा सदा तस्येन्द्रियाणि वश्यानि सदश्वा इव सारथेः। यस्त्वविज्ञानवान् भवत्यमनस्कः सदा अशुचिः न स तत्पदमाप्नोति संसारं चाधिगच्छति। यस्तु विज्ञानवान् भवति समनस्कः सदा शुचिः स तु तत्पदमाप्नोति यस्मात् यो न जायते। विज्ञानसारथिर्यस्तु मन
मनः प्रग्रहवान् नरः सोऽध्वनः पारमाप्नोति तद्विष्णो परमं पदम् इन्द्रियेभ्यः परा ह्यर्था अर्थेभ्यश्च परं मनः मनसस्तु परा बुद्धिः बुद्धेरात्मा महान् परः महतः परमव्यक्तम् अव्यक्तात् पुरुषः परः पुरुषान्न परं किञ्चित् सा काष्ठा सा परागतिः एष सर्वेषु भूतेषु गूढो आत्मा न प्रकाशते दृश्यते त्वग्र्यया बुद्ध्या सूक्ष्मया सूक्ष्मदर्शिभिः यच्चेद्वाङ्मनसि प्राज्ञस्तद्यच्चेत् ज्ञान आत्मनि ज्ञानमात्मनि महति नियच्चेतद्यच्चेत् शान्त आत्मनि उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत शुनस्य धारा निशिता दुरत्यया दुर्गम् पतस्तत् नवयो वदन्ति अशब्दम् अस्पर्शम् अरूपमव्ययम् तथा अरसम् नित्यमगन्धवच्च यत् अनाद्यनन्तम् महतः परम् ध्रुवम् निजाय तन्मृत्युमुखात् प्रमुच्यते अग्नेर्यतैको भुवनम् प्रविष्टो रूपम् रूपम् प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपम् रूपम् प्रतिरूपो बहिश्च वायुर्यतैको भुवनम् प्रविष्टो रूपम् रूपम् प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपम् रूपम् प्रतिरूपो बहिश्च सूर्यो यथा सर्वलोकस्य चक्षुर्न लिप्यते चाक्षुषैर्बाह्यदोषैः एकस्तथा सर्वभूतान्तरात्मा न लिप्यते लोकदुःखेन बाह्यः एको वशी सर्वभूतान्तरात्मा एकं रूपं बहुधा यः करोति तमात्मस्थं ये अनुपश्यन्ति धीरास्तेषां सुखं शाश्वतं नेतरेषाम् नित्यो नित्यानां चेतनश्चेतनानामेको बहूनां यो विदधाति कामान् तमात्मस्थं ये अनुपश्यन्ति धीरास्तेषां शान्ति शाश्वती नेतरेषाम् तदेतदिति मन्यन्ते अनिर्देश्यं परमं सुखम् कथं नु तद्विजानीयाम् किमुभाति विभाति वा न तत्र सूर्यो भाति न चन्द्रतारकम् नेमा विद्युतो भान्ति कुतो यमग्निः तमेव भान्तमनुभाति सर्वम् तस्य भासा सर्वमिदं विभाति ऊर्ध्वमूलो वाक्शाख एषोऽश्वत्थ सनातनः तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते तस्मिन् लोकाश्रिता सर्वे तदुनाथेति कश्चन एतद्वैतत् यदिदं किञ्च जगत् सर्वं प्राणये जति निःश्रितम् महद्यं वज्रमुद्यतव्य एतद्विदुरमृतास्ते भवन्ति अङ्कुष्टमात्र पुरुषोऽन्तरात्मा सदा जनानां हृदये सन्निविष्टः तं स्वाशरीरात् प्रवृहेन् कुञ्जादिवेशिकां धैर्येण तं विद्यात् शुक्रममृतमिति मृत्यु प्रोक्तां नाचिकेतोत लब्ध्वा विद्यामेतां योगविधिं च कृत्स्नम् ब्रह्म प्राप्तो विरजो अभूत् विमृत्युरन्योरप्येवम् यो विदध्यात्ममेव सहना भवतु सहनौ भुनक्तु सह वीर्यं कर ऐत्तरेयोपनिषत्
मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठित मा विरावीर्मा यदि वेदस्य मा आणीस्तः श्रुतं मे मा प्रहसीरनेनादीतेन होरात्रान् संददामृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवत्ववतु मामवतु वक्तारमवतु वक्तारम्